बजल है। यच्च ध्वनिकारेणोक्तम् अर्थसहृदयश्लाघ्यः काव्यात्मायो व्यवस्थितः वाच्य प्रदीयमानाख्यौ तस्य भेदावुभौ स्मृतौ। अत्र वाच्यात्मत्वं काव्यस्यात्मा ध्वनिः इति स्ववाक्यविरोधादेव अपास्तम्। स्ववाक्यमेव परस्परं विरुद्धमस्ति इत्यस्य अस्य व्याघातदोषः इत्युच्यते। पूर्वं यदुक्तं तद्विरुद्धतया अग्रे उच्यते चेत् व्याघातः व्याहतिः। तस्मात् काव्यस्यात्मा ध्वनिः इत्यत्रापि स्पष्टं किमपि नास्ति, तेन न उक्तमस्ति। तर्हि किं काव्यलक्षणं, तत् किं स्वरूपं काव्यम् इति उच्यते। वाक्यं रसात्मकं काव्यम्। अत्र वाक्यं काव्यम् इति स्वीक्रियते, शब्दार्थौ काव्यम् इत्यादिकं न, तदोषौ शब्दार्थौ, तत्र शब्दार्थौ इति स्वीकृतं, शब्दार्थौ सहितौ काव्यम्। शब्दार्थौ इति न, वाक्यं वाक्यं काव्यम्। वाक्यं काव्यं, कीदृशं वाक्यं काव्यं, रसात्मकं वाक्यं काव्यं भवति। रसात्मकं वाक्यम् अस्य विवरणम् एष एव अग्रे करिष्यति। रसस्वरूपं निरूपयिष्यामः। किमर्थमेवम् उक्तवान्? रसात्मकं वाक्यं काव्यं। सामान्यतः वाक्यम् अस्माभिः ज्ञायते, सर्वमपि वाक्यं न काव्यम्। रसात्मकं वाक्यं काव्यं, रसात्मकत्वं वाक्यस्य भवेदित्यर्थः। तर्हि रसः नाम कः इति प्रश्नः भवति, सामान्यानां प्रश्नः तथैव भवति, रसः कः इति। तस्मादुक्तवान् रसस्वरूपं निरूपयिष्यामः, तृतीयपरिच्छेदे वयं वक्ष्यामः इत्यर्थः। रसः इति कश्चन अस्ति, सः तृतीयपरिच्छेदे अस्माभिः निरूपयिष्यते। तर्हि रसात्मकम् इत्यत्र निर्वचनम् अथवा विग्रहः कथम् इति प्रदर्शयति। रस एव आत्मा। आत्मशब्दस्य स्वरूपम् इत्यर्थः अस्ति, स्वरूपार्थे आत्मशब्दः प्रयुज्यते। रसः एव आत्मा साररूपतया जीवनाधायको यस्य। आत्मशब्दः सारभागार्थे प्रयुज्यते, सत्यम्। आत्मशब्दः तथापि प्रयुज्यते, सारभागः। अयं जनः पुण्यात्मा भवति, पुण्यः प्रधानतया अस्ति तत्र इति कारणं तथा कथनं। गुणात्मकम् इत्यादिकं प्रयुज्यते खलु, आत्मकम् आत्मकम् इति प्रधानार्थे प्रयोगः भवति। साररूपतया, साररूपतया जीवनाधायकः। यद् वाक्यं यदस्ति, तद् वाक्यस्य जीवनं प्राणनं, तस्य चेतनं यदस्ति, तत् चेतनं येन लभ्यते सः आत्मा। साररूपतया अस्ति इति कारणात् वाक्यस्य चेतनाधायकः रसः काव्ये। वाक्यस्य सारांशः नाम रसः भवति काव्ये, यतोहि सः साररूपतया अस्ति, साररूपत्वेन वाक्ये विद्यते इति कारणात्।
रस एव आत्मा साररूपतया जीवन आधायक चैतन्य निष्पादक वाक्ये चैतन्यम इति न वाक्यस्य यत् चमत्कारवत्वादिकमस्ति तदेव तत् काव्ये चैतन्यवत् भवति चमत्कारवत्वादिकम् तेन विना तस्य काव्यत्वाभावस्य प्रतिपादित्वात् तेन विना अर्थात् रसेन विना तस्य अर्थात् वाक्यस्य काव्यत्वं नास्ति इति पूर्वमदानीम् अस्माभिः प्रतिपादितत्वात् रस एव आत्मतया यस्मिन् वाक्ये भवति तद्वाक्यं काव्यं भवितुमर्हति अन्यत् न तेन विना काव्यत्वं न भवति इति पूर्वं प्रदर्शितम् रसः अस्ति चेत् काव्यं यतो हि वाग्वैदग्ध्यप्रधानेऽपि रस एवात्र जीवितम् इति अग्निपुराणे उक्तं पुनः व्यक्तिविवेककारेण उक्तं काव्यस्य आत्मनि अङ्गिनि रसादिरूपे न कस्यचित् विमतिः काव्यस्य आत्मभूतः रसः एव इत्यत्र कस्यचिदपि विप्रतिपत्तिः वैमत्यं नास्ति व्यक्तिविवेककारेणापि उक्तं व्यासेनापि उक्तं पुराणे वाग्वैदुष्यं मुख्यमस्ति चेदपि रस एव अत्र प्रधानम् पुनः ध्वनिकारः अप्युक्तवान् इतिवृत्तमात्र निर्वाहेण कवेः आत्मपदलाभः न भवति इतिहासादेरेव तत्सिद्धेः ध्वनिकारः अप्युक्तवान् इति प्रदर्शितवान् ग्रन्थे इतिहासमात्रं कविः लिखति चेत् कवेः कवित्वपदप्राप्तिः न भवति तर्हि किं कर्तव्यं सरसतया प्रतिपादनीयं तदा कविः कविः इति पदं प्राप्नोति लेखकः कविः इति पदं प्राप्नोति इतिहासमात्रं करोति चेत् हिस्ट्री ग्रन्थैरेव तत् कार्यं सिद्ध्यति काव्यं कर्तव्यम् इति नास्ति यदि काव्यं कर्तव्यं तर्हि तत्र हिस्ट्री मात्रं न लेखनीयम् इत्यर्थः रस एव प्रधानः इति रसः नाश्चेत् काव्यस्य न काव्यत्वम् तेन विना तस्य नाम वाक्यस्य काव्यत्वाभावस्य प्रतिपादितत्वात् काव्यत्वाभावस्य प्रतिपादितत्वात् नाम काव्यस्य अभावः प्रतिपादितः अस्ति इति कारणात् रस्यते इति रसः इति व्युत्पत्तियोगात् भाव तदाभासादयोपि गृह्यन्ते रसः कस्मिंश्चित् दिने उक्तम् इति स्मरामि रसः भावः भावाभासः भावोदयः भावसन्धिः भावशान्तिः भावशबलता इति अष्टौ प्रकाराः उक्ता ते सर्वे रसाः इति उच्यन्ते किमर्थं रस्यते इति रसः इति व्युत्पत्तिः तत्रापि सम्भवति सम्बध्यते व्युत्पत्तियोगात् रसः इति शब्दस्य व्युत्पत्तिः इत्थमस्ति रस्यते इति रसः रस आस्वादे इति कश्चन धातुः अस्ति ततः व्युत्पन्नः अयं शब्दः रस्यते इति रसः तद्व्युत्पत्तिसम्बन्धः भावेऽपि भवति सोऽपि रस्यते आस्वाद्यते भावाभासे रसाभासेऽपि सम्भवति भावसन्धौ भावशान्तौ सर्वत्र भवति आस्वादः सम्भवत्येव तस्मात् रस्यते इति व्युत्पत्तिः तत्र सर्वत्र सम्बध्यते इति कारणात् रस्यते इति रसः इति व्युत्पत्तियोगात् भावाभासादयोऽपि गृह्यन्ते रसः इति शब्देन गृह्यते रस एव स्यादिति नास्ति वाक्ये भावः अपि भवतु भावाभासः अपि भवतु रसाभासः अपि भवतु भावसन्धिरपि भवतु भावशान्तिरपि भवतु
प्रागेव सः स्पष्टीकृतः कुत्रचित् वाक्ये भावः अस्ति भावात्मकमिदं वाक्यं तस्मात् काव्यं न इति कोऽपि हठात् वक्तुं न शक्नोति भावोऽपि रसः व्युत्पत्तियोः भावाभासादयोऽपि गृह्यन्ते रसः नाम कः इति न ज्ञायते निरूपयिष्यामः इत्युक्तवान् अग्रे तस्य किं लक्षणं कीदृशः अस्ति रसः इति वयं तृतीयपरिच्छेदे वक्ष्यामः तथापि सम्प्रति किञ्चित् स्थूलपरिचयः भवतु इति कारणात् उदाहरणश्लोकः उपस्थाप्यते रसो यथा तत्र रसो यथा शून्यं वासगृहं विलोक्य शयनादुत्थाय किञ्चिच्छनैः निद्राव्याजमुपागतस्य सुचिरं निर्वर्ण्य पत्युर्मुखं विश्रब्धं परिचुम्भ्य जातपुलकाम् आलोक्य गण्डस्थलीं लज्जानम्रमुखी प्रियेण हसत बाला चिरं चुम्बिता अमरुशतकम् इत्यस्ति अमरुः इति कश्चन कविः शतकं कृतवान् तस्मात् तथा उच्यते अमरुशतकम् अमरुशतके इदं पद्यम् अस्ति सर्वे श्लोकाः शृङ्गारवर्णनपराः अमरुशतके एकः श्लोकोऽपि प्रबन्धशतशतायते इति वाक्यमस्ति तस्मिन् ग्रन्थे वर्तमानः एकः श्लोकः अपि प्रबन्धवत् महाकाव्यवत् दृश्यते इत्यस्ति शृङ्गारप्रधानेषु काव्येषु अत्यन्तं प्रसिद्धमिदम् अमरुशतकं तत्रत्यमिदं पद्यम् एषः स्वीकृतवान् अर्थः एवमस्ति तरुणी कापि एवं करोति काचित् तरुणी शून्यं वासगृहं विलोक्य वासगृहं नाम शय्यागृहम् इत्यर्थः शय्यागृहं शून्यं शून्यं नाम यत्किञ्चित् जनरहितं गृहं यत्किञ्चित् जनरहितं पूर्वकाले गृहाणि वर्तन्ते स्म तत्र सामूहिकं शयनं भवति स्म प्रकोष्ठाः पृथक् पृथक् इति न भवन्ति स्म इदानीमपि बहुत्र तथा दृश्यते सामूहिकशयनं मम बेड्रूम् पृथक् इति न भवति स्म पिधानादिकं तत्र द्वारस्य इत्यादिकं न भवति स्म तस्मात् वासगृहम् इति वासगृहं समग्रं गृहमपि अत्र शय्यागृहम् वासगृहं निर्जनं मत्वा निर्जनं मत्वा इत्यस्य भावेन एवमर्थः कल्पनीयः भवति कस्मिंश्चित् गृहे शय्यास्थानं यदस्ति तस्मिन् स्थाने कोऽपि नास्ति कार्यार्थम् अन्यत्र अन्यत्र गतवन्तः स्युः गृहे केऽपि न सन्ति तस्मात् शून्यमेतत् कुतः शून्यशब्दः शुनः अपि अभावः यदा भवति तदा शून्यम् इति वक्तव्यम् शून्यशब्दस्य स्वारस्यं तथा भवन्तः अवलोकयन्तु रात्रिकाले ग्रामप्रदेशे इत्यादिषु अथवा स्पष्टतया अनुभूयते तत्र पुरप्रदेशे तथा न दृश्यते पुरप्रदेशः अयं कृत्रिमता भूयिष्ठः अस्ति सर्वं कृत्रिममत मध्यरात्रिकाले भवन्तः उत्तिष्ठन्तु कर्णं कुत्रचित् यच्छन्तु शुनकः कुत्र दूरे भषन् तिष्ठति भषणं श्रूयते तर्हि दूरे प्रायः द्विवादनात् अथवा त्रिवादनात् परं किञ्चित् कालपर्यन्तं सर्वं शान्तं भवति शुनकः अपि न भषति किमपि न भवति
जनानां वार्तालापः न भवति पक्षिणां पूजनं न भवति शुनकः अपि न पश्यति तत् शून्यम् इति तथा निःशब्द परिस्थितिः भवति तत् शून्यं वस्तुतः ततः परं जनराहित्यार्थे शून्यं शून्यम् इति प्रयुक्तम् अयं प्रदेशः शून्यः नाम निर्जनपरिसरः इत्यर्थः शून्यशब्दस्य मूलं स्वारस्यमेव शून्यं वासगृहं विलोक्य अस्माकं वासगृहमिदं शून्यं जनरहितमस्ति इति दृष्ट्वा शनैः शयनात् उत्थाय किञ्चित् शनैः किञ्चित् मन्दं मन्दं शयनात् उत्थाय शय्यातः उत्थाय निद्राव्याजम् उपागतस्य पत्युः मुखं सुचिरं निर्वर्ण्य निद्रायाः व्याजं कृत्रिमरूपं निद्रायाः कृत्रिमवेषम् उपागतस्य प्राप्तस्य पत्युः स्वभर्तुः मुखं निर्वर्ण्य मुखं सम्यगवलोक्य निर्वर्णनं नाम दर्शनं दर्शनमपि कीदृशं स्यात् समग्रतया दर्शनं पूर्णतया परिशीलनं निर्वर्णनम् इत्युच्यते निर्वर्ण्य कालिदासः एनं शब्दं सुष्ठु सुष्ठु प्रयुङ्क्ते कालिदासः निर्वर्ण्या नाम तथा अर्थः केचन लोके तथा दृश्यन्ते वयं मार्गेण गच्छामः तर्हि पार्श्वे तिष्ठति यः कोऽपि आगच्छतु एवं पश्यति वयमपि मानवाः एव न सन्ति वा तथा जनाः लोके बहवः सर्वं पश्यति परिचयः नास्ति तेन प्रयोजनं नास्ति फलं न लभ्यते तथापि पश्यति पादं पश्यति भवतः ब्रेन् परिवर्तितमस्ति एवं स्थापनीयं ब्रह्म एवं पृष्ठतः कृत्वा स्थापितं किमपि जातं तत् निर्वर्णनं नाम तत् सामग्र्येण परिशीलनं निर्वर्णनं निर्वर्ण्य समग्रतया दृष्ट्वा इत्यर्थः निर्वर्ण्य पत्युः मुखं पूर्णतया दृष्टवती पतिरपि कीदृशः निद्रायाः व्याजं गतवान् निद्रां न गतवान् निद्राणः इव दृश्यते निद्रां न गतवान् कीदृशमस्ति तद् निद्राव्याजं गतस्य पत्युः मुखं निर्वर्ण्य सुचिरं तदपि दीर्घकालपर्यन्तं किञ्चित् दीर्घकालपर्यन्तं दृष्टवान् तथा दृष्ट्वा विश्रब्धं परिचुम्ब्य विश्रब्धं परिचुम्ब्य नाम विश्वासपूर्वकं सकलविधभयलज्जादिकं त्यक्त्वा इत्यर्थः विश्वासपूर्वकं किमपि न भवति इदानीं मम भीतिर्नास्ति लज्जापि नास्ति इति विश्वासपूर्वकं परिचुम्ब्य चुम्बनं कृत्वा चुम्बनं कृत्वा सा बाला या अस्ति बाला सा हसता प्रियेण चुम्बिता हासं कुर्वता प्रियतमेन चुम्बिता किं जातं
एषा यदा चुम्बनं कृतवती तदा किं जातं तस्याः न तस्य प्रियतमस्य गंडस्थलं यदस्ति गंडस्थलं पुलकितं जातं रोमांचितं जातं चुम्बनं प्राप्तवान् चुम्बनेन रोमांचितं जातं रोमांचनं यदा दृष्टं तया पत्युः मुखे तदा सा ज्ञातवती यत् एषः स्वापं न करोति एषः जागरितः एव बहु डेंजर जातम् जागरित एव अस्ति अन्यथा एवं संवेदनं न दृश्यते जातपुलकां गंडस्थलीं आलोक्य पत्युः इति पूर्वशब्दतः स्वीकरणीयं पत्युः जातपुलकां उत्पन्न रोमांचां गंडस्थलीं गंडस्थलं नाम कपोलप्रदेशः कपोलप्रदेशम् अवलोक्य जातपुलकां आलोक्य गंडस्थली गंडस्थली नाम गंडस्थलं गंडस्थलं नाम कपोलप्रदेशः आलोक्य कीदृशी जाता लज्जा नम्रमुखी जाता सा वस्तुतः प्रियतमः जागरितः यदा भवति तदा चुम्बनादिकं कर्तुं न शक्नोति किन्तु भर्तुः मुखं मया चुम्बनीयमिति सा सर्वदा इच्छति किन्तु चुम्बनं कर्तुं न पारयति लज्जादिकारणात् चुम्बनं मया कर्तव्यं कर्तव्यं चेत् कदा कर्तव्यं सः यदा पूर्णतया सुषिप्तावस्थायां तिष्ठति तदा कर्तुं शक्यम् इति सा निर्णीतवती सः सुप्तः अस्ति इति इदानीं सुचिरं परीक्ष्य निर्वर्ण्य बहु दीर्घकालपर्यन्तम् ओब्सर्व् कृतवती कीदृशी स्थितिः अस्ति इदानीं ओ पतिः पूर्णतया निद्राणः अस्ति इदानीं चुम्बनं शक्यम् इति चिन्तितं चुम्बनं कृत्वा झटिति स्वापा क्रियते इति न ज्ञायते एवं चिन्तितवती लज्जा नम्रमुखी सा बाला बाला नाम तरुणी इत्यर्थः कौमारं प्राप्तवती अस्ति सा हसता प्रियेण मन्दहासं कुरुता कुर्वता प्रियतमेन चिरं दीर्घकालपर्यन्तं चुम्बिता सा एव चुम्बनं प्राप्तवती एषा चुम्बितुम् उद्युक्ता इदानीं सा एव चुम्बनं प्राप्तवती एवं स्थितिः अस्ति गण्डस्थ पूर्वतः स्वीकरणं पत्युः गण्डस्थलं पूर्वतः पत्युः गण्डस्थलं भवति पुनः त्वाप्रत्ययः लप्रत्ययः कर्तरिप्रयोगे एव भवति इति नास्ति कर्मणि प्रयोगे अपि त्वाप्रत्ययः लप्रत्ययः प्रयोक्तुं शक्यते तस्मात् अन्वयः भवति शून्यं वासगृहं विलोक्य शून्यं निर्जनं जनरहितं वासगृहं दृष्ट्वा किञ्चित् शनैः शयनादुत्थाय निद्राव्याजं निद्रायाः कृत्रिमरूपं कृत्रिमवेषं प्राप्तस्य पत्युः स्वभर्तुः मुखं सुचिरं निर्वर्ण्य मुखं किञ्चित् दीर्घकालपर्यन्तं सम्यक् परिशील्य विश्रब्धं परिचुम्ब्य विश्वासपूर्वकं चुम्बनं कृत्वा जातपुलकां गण्डस्थलीम् आलोक्य लज्जानम्रमुखी पत्युः जातपुलकां रोमाञ्चनयुक्तां गण्डस्थलीं कपोलस्थलम् आलोक्य दृष्ट्वा लज्जा नम्रमुखी सती या बाला अस्ति लज्जया नम्रमुखी जाता या बाला सा
हसता प्रियेण मंदहासं कुर्वाणेन प्रियतमेन चिरं चुंबिता दीर्घकाल पर्यन्तं चुंबन चुंबिता। अत्र हि संभोग श्रृंगाराख्यो रस श्रृंगारे द्वैविध्यमस्ति संभोग श्रृंगारः विप्रलंभ श्रृंगारः गतवर्षे अस्माभिः दृष्टमासीत् संभोग श्रृंगारः विप्रलंभ श्रृंगारः नायक नायिकयोः ऐकाधिकरण्यम् एकाधिकरणम् अस्ति चेत् अर्थात् पुरस्तादेव नायकः अस्ति तत्पुरस्तादेव नायिका अपि अस्ति तयोः परस्पर स्पंद प्रतिस्पंदनानि वर्ण्यन्ते चेत् संभोग श्रृंगारः संभोग श्रृंगारः साक्षात् संभोग एव कर्तव्यः इति नास्ति अलंकारशास्त्रे तथा नास्ति वात्स्यायनशास्त्रे भवितुमर्हति अलंकारशास्त्रे तथा न संभोगशृङ्गाराणां संभोग एव कर्तव्यः इति नास्ति नायकं दृष्ट्वा नायिका हासं करोति इति वर्णनं कृतं संभोगशृङ्गारः परस्पर स्पन्द प्रतिस्पन्दनानि वर्ण्यन्ते चेत् संभोगशृङ्गारः तयोः यदि वियोगः भवति तर्हि विप्रलम्बशृङ्गारः इति उच्यते वियोगः अर्थात् नायकनायिकयोः वैयधिकरणीयं वियोगः वियोगस्य वर्णनं भवति चेत् विप्रलम्बशृङ्गारः इति भवति अत्र संभोगशृङ्गारः स्पष्टमस्ति विभाव अनुभावादयः विभावः नायकः नायिका च अनुभावः वासगृहस्य अवलोकनम् अनुभावः नाम चेष्टा क्रिया वासगृहस्य अवलोकनम् शनैश्शनैरुत्थानम् मुखस्य निर्वर्णनम् पुनः विश्वासपूर्वकं चुंबनं पुनः रोमाञ्चः अपि च लज्जा नम्रीभवनं हासः चुंबनं नानाक्रियाः सन्ति अनुभावाः शृङ्गाराभिव्यञ्जक अनुभावाः सन्ति सञ्चारिभावाः अपि सन्ति केपि न सन्ति इति किञ्चित् उत्सुकत्वं जातं जागृतिपूर्वकं परीक्षणं कृतवती ततः परं लज्जा जाता भावः उत्पद्यते अपरः भावः आगच्छति सञ्चारिभावः अपि सन्ति येषां मिश्रणम् एव अपि च हासः अपि वर्णितः प्रियतमस्य विभाव अनुभावसञ्चारिभावानां संयोगः जातः रसनिष्पत्ति अत्र हि संभोगशृङ्गाराख्यो रसः रसः नाम इत्थं भवति इति वर्णनं रसः वस्तुतः सहृदये हृदये अनु भवति वस्तु सहृदये हृदये भवति श्लोकं श्रुत्वा कश्चन तथा किमपि न अनुभूयते अस्माभिः इति ब्रूयात् तथा न अनुभूयते तदा मूड् आवश्यकं तथा मूड् अस्ति चेदेव तथा अनुभवः भवति हृदयसिद्धता आवश्यकी अस्ति तदा एव तत् सम्यक् भाति यदा कदापि अस्माभिः गानं कर्तुं न शक्यं गानार्थम् इद मूड् अस्ति तदा सम्यक् गानं भवति यदा कदापि गानं करोति चेत् सम्यक् गानं न भवति तथा एव शृङ्गारानुभव शृङ्गारादीनाम् अनुभवाय किञ्चित् पर्टिक्युलर् मूड् अस्ति तन् मूड् मध्ये एव तत् रसः तर्हि एषः श्लोकः यद् वाक्यमस्ति श्लोक एव वाक्यम् एतद् वाक्यं काव्यं भवति रसात्मतत्त्वात्
शृङ्गाररसः अस्ति इदानीं भावस्य उदाहरणं दीयते भावो यथा महापात्र राघवानंद सांधि विग्रहिकाणां ओ महापात्र इति सर्वं उत्कलदेशे अध्याप्यस्ति महापात्र महापात्रः नाम सः राज्ञः प्रधानः मंत्री भवति स्म सः महापात्रः शब्देन उच्यते स्म प्रायः अयं कस्यचित् राज्ञः प्रधानः मंत्री आसीत् राघवानंद सांधि विग्रहिकाः बहवः सन्ति वा एक एव गौरवा तथा उच्यते राघवानंद सांधि विग्रहिकाः बहवः इमं श्लोकं कृतवन्तः इति नार्थः एक एव यथा अस्माभिः शंकराचार्यैः उच्यते स्वामीपादैः उच्यते इति उक्तता गौरवेण प्रयोगः सांधि विग्रहिकः नाम द्वयोर् नृपयोर्मध्ये सन्धिं कारयति अथवा युद्धं वा कारयति सांधि विग्रह तेषां कश्चन श्लोकः अस्ति यस्यालीयत शल्कसीम्नि जलदि पृष्ठे जगन्मण्डलं दमुष्प्रायां धरणी नखे दितिसुताचीशः पदे रोदसी क्रोधे क्षत्रगणः शरे दशमुखः पाणौ प्रलम्बासुरः ध्याने विश्वमसौ अधार्मिककुलं कस्मै चिदस्मै नमः राघवानन्दसान्धिविग्रहिकाणाम् अयं श्लोकः यस्य शल्कसीम्नि जलधिः अलीयत यस्य पृष्ठभागे तत्रापि अधः पार्श्वे अधोभागे अधोभागः शल्कभागः इत्युच्यते यः मत्स्यः भवति मत्स्यः मत्स्यस्य अत्र पृष्ठभागे अधोभागः यः अस्ति अस्य शल्कः इति नाम शल्कसीम्नि शल्कभागे जलधिः अलीयत मत्स्यावतारं कृतवान् नारायणः तदा तस्य शल्कसीम्नि जलधिः समुद्रः लीनो जातः यस्य शल्कसीम्नि जलधिः अलीयत यस्य पृष्ठे जगन्मण्डलम् अलीयत यस्य पृष्ठभागे समग्रं जगन्मण्डलं लीनं जातं कुर्मावतारं दमुष्ट्रायां धरणी अलीयत यस्य दमुष्ट्रा नाम अग्रे विद्यमानः दन्तः दमुष्ट्रा इत्युच्यते वराहावतारः सूकररूपेण समागत्य एषः हिरण्याक्षनामकं राक्षसं हत्वा धरणिम् उद्धृतवान् हिरण्याक्षः विष्णुं हन्तुं वैकुण्ठलोकं गच्छन्नासीत् मध्ये मार्गं नारदः दृष्टः नारदः तं पृष्टवान् यत् भवान् कुत्र गच्छति एवमहं विष्णुं हन्तुमुद्युक्तः अस्मि इति तदा विष्णोः हननं क्रियते वा नारदः पृष्टवान् किञ्चित् हास्यादिकं कृतं नारदेन तदा नारदः उक्तवान् विष्णुः हन्तुं न शक्यः तर्हि कथं हन्तव्यः इति उपायं पृष्टवान् हिरण्याक्षः नारदः उक्तवान् कस्यचित् लोके तस्य पत्नी पीड्यते चेत् भर्ता अत्यन्तं क्रुद्धो भवति महाविष्णुः बहु शान्तः सः
युद्धं न इच्छति युद्धं करोतु इति भवान् इच्छति चेदपि सा न इच्छति पूर्वकाले तथा आसीत् युद्धम् इच्छति चेदेव युद्धं कर्तव्यम् अन्यथा युद्धं न कर्तव्यं नैव क्रियते स्म इदानीं तथा न सुप्ता अस्ति चेदपि गत्वा ढं क्रियते पूर्वकाले तथा न अपि च सः यदा सुप्तः भवति तं कालमेव प्रतीक्षन्ते इदानीं तं कालं प्रतीक्षन्ते तदा सुप्तावस्थायामेव गत्वा अटेक् कुर्वन्ति अयं कालः पूर्वकाले तथा नासीत् समबलयोर्मध्ये युद्धं भीष्मस्य युद्धं सहदेवेन साकं न कर्तव्यं नैव क्रियते अर्जुनेन सह यदि क्रियते अर्जुनेन साकं येन केनचित् युद्धं न क्रियते स्म तथा धर्ममार्गः आसीत् हिरण्याक्षः ओ विष्णुः शान्तः अस्ति वा तर्हि न करिष्यति युद्धं तर्हि किं करणीयं अरे तस्य प्रियतमा अस्ति भूदेवी तस्य भार्या अस्ति भवान् तां पीडयतु तदा विष्णुः क्रुद्धो भवति यदा क्रुद्धो भवति तदा युद्धं सम्भविष्यति इति उक्तम् विष्णोः पत्नी द्वयं श्रीदेवी भूदेवी तत् वराहपुराणे अस्ति वराहपुराणे तदा तथा उक्त्वा नारदः कथा हिरण्याक्षः ओ ऐडिया बहु सम्यक् अस्ति इति अधः दृष्टवान् भूदेवी दृश्यते आकाशमण्डले ये ग्रहाः सन्ति तन्मध्ये अन्तर्भूता भूमिः ग्रहकायानां मध्ये अन्तर्भूता भूमिः सः ऊर्ध्वप्रदेशात् पश्यति एव भूमिः कन्दुकवत् दृश्यते तदा एव धावनं कृत्वा भूमिम् एव हस्तेन गृह्णाति भूमिं हस्तेन गृह्णाति हिरण्याक्षः चेत् तस्य कायपरिमाणं कियत् स्यात् कीदृशः राक्षसः हे मिथ्या स्यात् मिथ्या स्यादिति वक्तुं तव किमपि प्रमाणं नास्ति किन्तु तस्य तादृशपरिमाणमासीत् इत्यत्र अस्माकं पुराणप्रमाणमस्ति व्यासप्रमाणमस्ति तव किं प्रमाणं वदतु किमपि प्रमाणम् वृथा भवान् भवानेव प्रमाणम् एतत् न स्वीकृ मुदा मुखमुखरत्वं तत् कुत्सितं मुदा मुखरत्वं मुदा वार्तालापः व्यर्थतया तादृशः हिरण्याक्षः तादृशस्य हनने भगवान् आवश्यकः भगवान् कीदृशः उत्पन्नः महावराहः इत्युच्यते केवलं दमुष्ट्रया सह द्वाभ्यां दमुष्ट्राभ्यामेव तं केवलम् एवं प्रेरितः दमुष्ट्राभ्यां वराहः तेन स एवं पतितः मृतये तर्हि वराहः कियत् परिमाणयुक्तः स्यात् महावराः वराः नाम कश्चित् अत्र सूत्रं दृष्ट्वा वराः इति मुखं प्रक्षाल्य आगच्छति तव मुखं दुर्गन्धयुक्तं भवति तादृशवाक्ये उच्चारे कोल्गेट् द्वारा न गच्छति जपं रामजपं करोतु गच्छति कोल्गेट् द्वारा तादृशगन्धः न गच्छति तादृशवराः तत्र धरणिः लीना इति बहु सम्यक् उक्तं कविना दमुष्ट्रायां धरणिः सामान्यं वाक्यं नास्ति नारदः
अग्रे किं भविष्यति सर्वं जानाति एवमेव भवेत् ईदृशं पापं अग्रे घटेत एव तथा घटते चेदेव अस्य मृत्युर्भवति इति सर्वं जानाति अस्य पापस्य परिमाणं पूर्यते तदा फिनिश भवति अपि च भूदेव्याः अपि प्रारब्धम् अस्ति अरे नारदः ब्रह्मज्ञानी नारदः जोकर् न भवति फिल्म इंडस्ट्री मध्ये जोकर् जातः अस्ति नारदः नारदः जोकर् न नारदः शुद्ध ब्रह्मज्ञानी प्राय फिल्म इंडस्ट्री जना नरकं गच्छन्ति इति अहं चिन्तयामि यतो हि साक्षात् परब्रह्म वस्तु नारदः सामान्यः ये ज्ञानिनः सन्ति तेषां तालिकायां नारदः अपि तिष्ठति ज्ञानिनां गणना एव तथा क्रियते सनक सनन्दनः सनत् सुजातः नारदः शुकः वामनः वामदेवः याज्ञवल्क्यः अष्टावक्रः जनकराजः कहोळमपि एवं केचन सन्ति तत्र नारदाप्यन्यतमः वसिष्ठः वसिष्ठः न ज्ञानी व्यासः ज्ञानी तादृशः अस्ति अहं ब्रह्मास्मि नारदः तत्र हासः नै नखे दितिसुताधीशः दितिसुताधीशः दितिः इति कश्यपस्य भार्या तस्याम् उत्पन्ना सर्वे दैत्याः इति उच्यन्ते दैत्याधीशः आसीत् हिरण्यकशिपुः सः नखे एव लीनः सत्यं नखेन एव मरणं प्राप्तं कीदृशं सामर्थ्यं परमात्मना सामर्थ्यं कीदृशं हिरण्याक्षं दमुष्ट्रया नाशितवान् दमुष्ट्रया सः भक्षणं न कृतवान् एवम् एकवारम् आघातं कृतवान् तेनैव सः पतितः तादृशमहाकायवान् राक्षसः पतितः नखेन एषः मृतः एतदपि बहु प्रसिद्धमेव अस्ति नखेन मृतः आसीत् हिरण्यकशिपुः पदे रोदसि द्वयोः पादयोः मध्ये रोदसि भूलोकः आकाशलोकः रोदसी नाम लोकद्वयं भूलोकः अन्तरिक्षलोकः रोदसी इति शब्देन उच्यते तत्पदे लीनं वामनामतारे दमुष्ट्रायां धरणी इत्यत्र वराहावतारः नखे लीनः इत्यत्र नरसिंहावतारः पदे रोदसी इत्यत्र वामनावतारः वामनः तथा कृतवान् बलिचक्रवर्तिनः कथा प्रायः भवद्भिः ज्ञायते वामनपुराणे बहु सम्यक् वर्णितमस्ति क्रोधे क्षत्रगणः परशुरामावतारः अत्र उच्यते भूमण्डले स्थितान् प्रायः सर्वान् क्षत्रियान् नाशितवान् परशुरामः तस्य क्रोधः तथा आसीत् निष्क्षत्रियां पृथिवीं करिष्यामि इति सः उद्युक्तः क्षत्रियरहितां पृथिवीं करिष्यामि सर्वान् क्षत्रियान् कचा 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 नाशितवान् सर्वे क्षत्रिया मृता दशरथः जनकराजः न मृतौ तस्य एवमासीत् यः जनः यः क्षत्रियः दीक्षितः भवति अर्थात् यज्ञे स्थितः भवति तम् अहं न मारयामि इति मनसा सः गृहीतः परशुरामः
अन्यथा यः यः क्षत्रियः लभ्यते तं तं मारयति गत्वा गत्वा मारयति तथा कृत्वा एकोनविंशति न एकविंशतिः सरोववरान् कृत्वा एकोनविंशति रक्तसरोववरान् कृत्वा तत्र पितॄणां कृते पिण्डं दत्तवान् परशुराम क्षत्रियाणां रक्ते समग्रं भूमण्डलं हस्ते गृहीतवान् परशुरामः यतो हि तस्मिन् काले सर्वे क्षत्रियाः महर्षीणां पीडकाः आसन् महर्षीन् गत्वा पीडयन्ति स्म यज्ञप्रक्रियां नाशयन्ति स्म क्षत्रियाः एव गत्वा इदानीं तथा किञ्चित् चलत् कश्चन परशुरामः आवश्यकः इति अहं चिन्तयामि कश्चन परशुरामः आवश्यकः बुद्धिजीविनः कर्णाटके केचन सन्ति ते एकं मीटिङ्ग् कृतवन्तः मीटिङ्ग् मध्ये निर्णयं कृतवन्तः बेङ्गलूरुपुरप्रदेशे देवमन्दिराणि यानि सन्ति तेषु एकं मन्दिरं यत्किञ्चित् स्थापनीयम् अन्यत् सर्वं डेमालिश् करणीयम् इति राज्यपालः यः भवति खलु तस्मै पत्रं प्रदत्तं बुद्धिजीविनः कश्चन परशुरामः आवश्यकः इति भाति समग्रान् क्षत्रियान् नाशितवान् भारविः सम्यक् वर्णयति त्रिसप्तकृत्वो जगतीपतीनां हन्ता गुरुर्यस्य स जामदग्न्यः जामदग्न्यः भार्गवरामः सः त्रिसप्तकृत्वः जगतीपतीनां हन्ता एकविंशतिवारं समग्रं भूमण्डलं प्रदक्षिणीकृत्य क्षत्रियान् नाशितवान् त्रिसप्तकृत्वो जगतीपतीनां हन्ता गुरुः यस्य स जामदग्नि शरे दशमुखः बाण अत्र रामावतारः वर्णितः दशमुखः रावणः शरे लीनो जातः पाणौ प्रलम्बासुरः कृष्णावतारः वर्णितः प्रलम्बासुरः हस्ते न एव मृतो जातः कृष्णस्य तादृशं सामर्थ्यं प्रलम्बासुरः अत्यन्तं लोकपीडकः आसीत् बहु भयङ्करः आसीत् कृष्णः केवलं हस्तेन एव झट् जातः मृतः ध्याने विश्वं लीनम् बौद्धावतारः बुद्धः ध्यानस्थितौ एव सर्वदा दृश्यते ध्याने विश्वमेव लीनं जातं बुद्धस्य दृष्ट्या जगन्नाथ जगन्मिथ्य विश्वमेव लीनं ध्याने असौ खड्गे असिः खड्गे खड्गः असौ खड्गे अधार्मिककुलं लीनं अधार्मिककुलं दुर्जनानां धर्मभ्रष्टानां कुलं लीनं यस्य खड्गे कल्क्यवतारः सः यः कोऽपि भवतु तस्मै नमः कस्मैचित् तस्मै नमः सः कः इति न उक्तः अग्रे पश्यामः।